अथ गायत्री घनपाठः। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। तत्सवितुर्वरेण्यं सवितुर्वरेण्यं सवितुर्वरेण्यं भर्गो वरेण्यं सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो वरेण्यं भर्गो देवस्य भर्गो वरेण्यं भर्गो देवस्य भर्गो देवस्य धीमहि देवस्य भर्गो देवस्य धीमहि देवस्य धीमहि इति धीमहि धियो यो नो धियो यो नः यो नो यो नः प्रचोदयात् नो यो नः प्रचोदयात् नो नः प्रचोदयादिति प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।